Muka Panchasati Mandasmita Shatakam Shlokas 91 to 101. क्षेपीय क्षपयन्तु कल्मषभयान् यस्माकमल्पस्मित ज्योतिर्मण्डलचङ्क्रमास्तव शिवे कामाक्षि रोचिष्णवः। पीडा कर्मट कर्म घर्म समय व्यापारतापानल श्रीपातानव हर्षवर्षण सुधा स्त्रोतस्विनीशीकराः। श्रीकामाक्षि तव स्मितैन्दवमहः पूरे परिस्फूर्जति प्रौढां वारिधि चातुरीं कलयते भक्तात्मनां प्रातिभम्। दौर्गत्य प्रसरास्तमः पटलिका साधर्म्यमा बिभ्रते सर्वं कैरव साहचर्य पदवी रीत्यां विधत्ते परम्। मन्दारादिषु मन्मथारि महिषी प्राकाश्य रीतिं निजां कादाचित् कतया विशङ्क्य बहुशो वैषद्य मुद्रा गुणः। श्रीकामाक्षि तदीय सङ्गमकलाम् अन्धीभवत् कौतुकः सातत्येन तव स्मिते वितनुते स्वैरासना वासना। इन्दाने भवभीति होत्र निवहे कर्मौघचण्डानिल प्रौढिम्ना बहुलीकृते निपतितम् सन्तापचिन्ताकुलम्। मातर्मां परिषिञ्च किञ्चिदमलैः पीयूषवर्षैरिव श्रीकामाक्षि तव स्मितद्युतिकणैः शैशेर्यलीलाकरैः। भाषाया रसनाग्रखेलनजुषः शृङ्गारमुद्रा सखी लीला जातरते सुखेन नियम स्नानाय मेनात्मजे। श्रीकामाक्षि सुदामयीव शिशिरा स्त्रोतस्विनी तावकी गाढानन्दतरङ्गिता विजयते हासप्रभा चातुरी। सन्तापं विरलीकरोतु सकलं कामाक्षि मच्चेतना मज्जन्ती मधुरस्मिता मरदुनी कल्लोलजालेषु ते। नैरन्तर्यमुपेत्य मन्मथमरुल् लोलेषु येषु स्फुटं प्रेमेन्दु प्रतिबिम्बितो वितनुते कौतूहलं दुर्जटेः। चेतः श्रीरपयोधिमन्थनचल द्रागाख्यमन्ताचल क्षोभव्यापृति सम्भवां जननिते मन्दस्मित श्रीसुधा। स्वादं स्वादमुदीत कौतुकरसा नेत्रत्रयी शाङ्करी श्रीकामाक्षि निरन्तरं परिणमत् यानन्दवीचीमयी। आलोके तव पञ्चसायकरिपो उद्दाम कौतूहल प्रेङ्खन्मारुतघट्टन प्रचलिताद् आनन्ददुग्धाम्बुदेः। काचिद्वीचिरुदञ्चती प्रतिनवा संवित् प्ररोहात्मिका तां कामाक्षि कवीश्वरा स्मितमिति व्याकुर्वते सर्वदा। सूक्तिः शीलयते किमधृतनये मन्दस्मिता ते मुहुः माधुर्यागमसम्प्रदायमथवा सूक्तेर्नुमन्दस्मितम्। इत्थं कामपि गाहते मम मनः सन्देहमार्गभ्रमी श्रीकामाक्षि न पारमार्त्यसरणी स्फूर्तौ निधत्ते पदम्। क्रीडालोलकृपा सरोरुहमुखी सौदाङ्गणेभ्यः कवि श्रेणी वाक्परिपाटिकामृतजरी सूतिगृहेभ्यः शिवे निर्वाणाङ्कुर सार्वभौम पदवी सिंहासनेभ्यस्तव श्रीकामाक्षि मनोज्ञमन्दहसित ज्योतिष्कणेभ्यो नमः। आर्यामेव विभावयन्मनसि यः पादारविन्दं पुरः पश्यन्नारभते स्तुतिं स नियतं लब्ध्वा कटाक्षच्छविम्। कामाक्ष्या मृदुलस्मितां शूलहरी ज्योत्स्नावयस्यान्विताम् आरोहत्यपवर्गसौधवलभीम् आनन्दवीचीमयी। श्रीमात्रे नमः।